अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। संयुक्तराज्य अमेरिकादेशस्य त्रिदिवसीय सफलयात्रायाः अनन्तरं स्वदेशं प्रत्यागन्तुं प्रस्थितः प्रधानमन्त्री नरेन्द्र मोदी। विदेशमन्त्रालयेन कथितं प्रधानमन्त्रिणः यात्रावधौ भारतीयतायाः मूलभावः तत्र दृष्टिङ्गतः। प्रधानमन्त्री संयुक्त राष्ट्र महासभा प्रभृतिषु बहुपक्षीय संस्थासु परिष्काराय सबलं प्रतिपादितवान्। गाजा यूक्रेन देशयोः तावत् स्थितिविषये अपि अभवत् तत्र चर्चा। प्रधानमन्त्री नरेन्द्र मोदी न्यूयॉर्क नगरे यूक्रेन देशस्य राष्ट्रपतिं वोलोदिमिर् ज़ेलेन्स्की इत्येतम् अमिलत्। यूक्रेन देशेन भारतीयाः शान्तिप्रयासाः प्रशंसिताः। तत्रैव प्रधानमन्त्री मोदी वियतनाम राष्ट्रपतिना सह अपि द्विपक्षीय वार्ताम् अकरोत्। इस्राएल देशेन लेबनान देशे तीव्रीकृतम् आक्रमणं। हिज़्बुल्लाह इत्येतादृशानि सहस्रशः सङ्घटनानि लक्ष्यीकृतानि। प्रायः 500 जनानां मृत्युः, 1600तः अधिकाः च व्रणिताः। हिज़्बुल्लाह इत्येतेन अपि इस्राएल देशम् आलक्ष्य कृतं प्रत्याक्रमणम्। महाराष्ट्रे भाजपादलीया निर्वाचनसज्जता तीव्रीभूता। अमित शाह अद्य प्रभृति द्विदिनात्मक प्रवासार्थं महाराष्ट्रं गच्छेत्। नागपुरं छत्रपति संभाजीनगरं समेत्य विभिन्नस्थानेषु दलीयैः कार्यकर्तृभिः सह भवेत् उपवेशनम्। अथ कार्यकर्तृभिः सह निर्वाचनपरं निरीक्षणं कुर्यादसौ। जम्मू-कश्मीर क्षेत्रे अन्तिमचरणपराय मतदानाय भाजपा इत्येतस्य दलस्य नेता नितिन गडकरी अद्य कठुआ, उधमपुर, जम्मू इत्येतेषु स्थानेषु कुर्यात् नैर्वाचनिकीः प्रचारयात्राः। श्रीनगरे राहुल गान्धी कुर्यात् कांग्रेसदलीयं प्रचारम्। अथ हरियाणा राज्ये अपि सर्वाणि दलानि प्रचारकार्ये सन्ति संलग्नानि। 45तम्यां चेस चैंपियंस ओलंपियाड इत्यत्र प्रतियोगितायां भारतीयदलेन समाचरितं भव्यं प्रदर्शनम्। आर प्रगन्नानंद, वैशाली रमेश बाबू इत्येतयोः चेन्नई विमानपत्तने जातं भव्यं स्वागतम्। अथ वार्ताः विस्तृतीकृताः। प्रधानमन्त्रिणः नरेन्द्र मोदिनः संयुक्तराज्यामेरिकादेशस्य यात्रा सम्पन्ना। तावत् विदेशमन्त्रालयेन तदीया त्रिदिनात्मिकी एषा यात्रा सफला अस्ति प्रतिपादिता। ध्येयास्पदं यत् नैजं सकलाधिकारिककार्यक्रमं साफल्येन सम्पाद्य प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः न्यूयॉर्क नगरतः भारतं प्रति प्रस्थितः। विदेशमन्त्रालयेन प्रधानमन्त्रिणः नरेन्द्र मोदिनः संयुक्तराज्यामेरिकीया यात्रा समग्रतः अत्यन्तं सफला हि संसूचिता। विदेशसचिवः विक्रम मिस्री उक्तवान् यत् प्रधानमन्त्रिणः एषा यात्रा AI इति कृत्रिमबुद्धिमत्ता, प्रविधि, क्वांटम कम्प्यूटिंग, सेमीकण्डक्टर इत्येतेषां संवर्धनाय अत्यन्तं प्रमुखा संवृत्ता। असौ उक्तवान् यत् प्रवर्तमाने युगे प्रविधिः एव विकासस्य मुख्यसञ्चालकः अस्ति। तत्रैव संयुक्तराष्ट्रमहासभायां प्रवर्तमानसङ्घर्षविषयान् अथ ऊर्जा, स्वास्थ्य, जलवायूनां च वैश्विकसमाह्वानानि आलक्ष्य वैश्विकाभिशासनपरा चर्चा अभवत् इत्यपि असौ तत्र प्रत्यपादयत्। प्रधानमन्त्री नरेन्द्र मोदी न्यूयॉर्क नगरे यूक्रेन देशस्य राष्ट्रपतिं वोलोडिमिर् ज़ेलेन्स्की इत्येतं सम्मिलितवान्। मेलनानन्तरम् असौ सामाजिके सञ्जालपटले X इत्यत्र लिखितवान् यत् न्यूयॉर्क नगरे यूक्रेन देशस्य राष्ट्रपतिं वोलोडिमिर् ज़ेलेन्स्की इत्येतं सम्मिलितवान्। वयं द्विपक्षीयसम्बन्धानां दृढीकरणम् उद्दिश्य गतमासे यूक्रेन देशस्य निजयात्रावधौ विचारितानां परिणामानां प्रवर्तनाय प्रतिबद्धाः स्मः। यूक्रेन देशे प्रवर्तमानस्य संघर्षस्य शीघ्रतरसमाधानाय अथ शान्तिस्थिरतां समानेतुं भारतस्य समर्थनं पुनरपि उदीरितवान्। प्रधानमन्त्री नरेन्द्र मोदी न्यूयॉर्क नगरे स्थितायां संयुक्तराष्ट्रमहासभायाम् आयोजिते भविष्यशिखरसम्मेलनावधौ वियतनामदेशस्य कम्युनिस्ट् पार्टी इत्येतस्य महासचिवम् अथ वियतनामदेशस्य राष्ट्रपतिं टो लैम इत्येतं
मिलितवान्। अत्रान्तरे असौ सेप्टेम्बर् मासस्य आरम्भे दुरापन्नेन टाइफून् यागी इति प्रबलचक्रवातेन सञ्जातां क्षतिम् आलक्ष्य सहानुभूतिं प्रकटितवान्। तत्रैव ट्रोलैम् इत्येषः वियतनामदेशस्य समस्याकाले भारतद्वारा कृताः मानवीयसहायताः अवलम्ब्य प्रधानमन्त्रिणे नरेन्द्रमोदिने धन्यवादं प्रदत्तवान्। तावत् प्रधानमन्त्री नरेन्द्र मोदी न्यूयॉर्क नगरे होली सी इत्येतस्य प्रशासनस्य राज्यसचिवं कार्डिनल पिएत्रो पारालोन् इत्येतं मिलितवान्। तेन समं मेलनानन्तरं प्रधानमन्त्री सामाजिके सञ्जालपटले एक्स इत्यत्र अपि विज्ञापितवान् यत् न्यूयॉर्क नगरे होली सी इत्येतस्य राज्यसचिवेन कार्डिनल पिएत्रो पारोलिन् इत्येतेन समं समीचीना वार्ता समाचरिता इति। प्रधानमन्त्री नरेन्द्र मोदी संयुक्त राष्ट्र महासभायां समिट ऑफ द फ्यूचर इत्येतद्धि शिखर सम्मेलनं सम्बोधितवान्। प्रधानमन्त्री तत्र अन्ताराष्ट्रिय समुदायस्य समक्षं वैश्विक समृद्ध्यै भारतीयां दृष्टिम् उपस्थापितवान्। प्रधानमन्त्री उक्तवान् यत् भारतेन 25 कोटि संख्याकाः हि जनाः निर्धनरेखायाः बहिः आनीय प्रदर्शितमस्ति यत् सततविकासः सफलः भवितुमर्हति। असौ तत्र उक्तवान् यत् सततविकासाय प्राथमिकतां परिकल्प्य मानवकल्याणः, खाद्यसुरक्षा, स्वास्थ्यसुरक्षा च सुनिश्चेतव्याः इति। जब हम ग्लोबल फ्यूचर की बात कर रहे हैं तो ह्यूमन सेंट्रिक अप्रोच सर्वप्रथम होनी चाहिए। सस्टेनेबल डेवलपमेंट को प्राथमिकता देते हुए हमें मानव कल्याण, फूड, हेल्थ सिक्योरिटी यह भी सुनिश्चित करनी होगी। भारत में 250 मिलियन लोगों को गरीबी से बाहर निकालकर हमने यह दिखाया है कि सस्टेनेबल डेवलपमेंट कैन बी सक्सेसफुल। सक्सेस का हमारा यह अनुभव हम ग्लोबल साउथ के साथ साझा करने के लिए तैयार है। प्रधानमन्त्री तत्रैव उक्तवान् यत् आंगिकीय सार्वजनिकावसंरचना सेतुरूपा भवेत् न तु अवरोधात्मिकी। असौ कथितवान् भारतं स्वीयं डिजिटल पब्लिक इंफ्रास्ट्रक्चर इत्येतद्धि तन्त्रं जगते दातुं सिद्धमस्ति। वैश्विक शान्त्यर्थं, विकासाय, वैश्विक संस्थासु परिष्काराय च सबलमसौ तत्र प्रतिपादितवान्। अथ उक्तवान् यत् मानवतायाः सफलता अस्माकं सामूहिकशक्त्यां निहिता अस्ति न तु युद्धक्षेत्रे। प्रधानमन्त्री स्वकीये संयुक्त राज्यामेरिकीय प्रवासक्रमे 36-2000तमे वर्षे प्रथितायाः ओलिम्पिक प्रतियोगितायाः भारते समायोजनविषये महत्त्वपूर्णं वक्तव्यं स्वकं प्रकाशितवान्। असौ अवदत् यत् भारतम् एतदर्थं यथाशक्ति प्रयत्नं करोति। अचिरादेव अनुष्ठितस्य पेरिस् ओलिम्पिक इत्येतस्य समायोजनस्य विषयमपि प्रधानमन्त्री मोदी स्मृतवान्। ध्यातव्यमस्ति यत् पूर्वत्र स्वातन्त्र्यदिवसस्य अवसरे रक्तदुर्गतः अपि राष्ट्रं सम्बोधयन् असौ 36-2000तमे वर्षे प्रथितायाः ओलिम्पिक प्रतियोगितायाः भारते समायोजनविषये स्वीयाम् इच्छां प्रकटितवान् आसीत्। जम्मू कश्मीर क्षेत्रे आयोजयिष्यमाणस्य विधानसभा निर्वाचनस्य द्वितीयचरणाय प्रचारः गतसायम् अवसितः। एतस्मिन् चरणे 5 जनपदेषु व्यापृतेषु 26 विधानसभासनेषु सेप्टेम्बर् मासस्य 25तमे दिनाङ्के अर्थात् श्वः मतदानम् अनुष्ठास्यते। तावत् निर्वाचनस्य एतस्मिन् द्वितीये चरणे जम्मू संभागस्य रियासी, राजौरी, पुंछ जनपदेषु अथ कश्मीरोपत्यकायाः श्रीनगर बडगाम जनपदयोः च मतदानानि भविष्यन्ति। हिंसा विद्रोह दुष्प्रभावितेषु क्षेत्रेषु मतदातारः स्वीयाधिकारं प्रयोक्तुं सर्वथा सन्नद्धाः दृश्यन्ते। केन्द्रीय मंत्री अमित शाहः महाराष्ट्र विधानसभा निर्वाचन काले महाराष्ट्र राज्यीयं स्वीयं प्रथमं प्रवासं कुर्यात्। एतस्मिन् अवसरे असौ नागपुरे, छत्रपति संभाजीनगरे अथ नाशिकनगरे च प्रमुखोपवेशनानि सम्बोधयेत्। अमित शाहः एतस्मिन् प्रवासावधौ विदर्भ, मराठवाड़ा, उत्तर महाराष्ट्र इत्येतेषु स्थलेषु भाजपा कार्यकर्तृभिः सह संवादमपि कुर्यात्।
हिमाचलप्रदेशे मस्जिद् इत्येतेन सम्बद्धस्य विवादस्य मध्ये सिरमौर जनपदस्य शिलाई क्षेत्रे अनतिचिरं हिन्दुसङ्घटनानां सदस्याः अथ साधारणाः अपि स्थानीयजनाः विरोधप्रदर्शनार्थम् अधिमार्गम् आगताः आसन्। विरोधप्रदर्शनरताः सर्वे हि ते शिमलानगरस्य सञ्जौली क्षेत्रे आरक्षिभिः विहितस्य दण्डप्रहारपरस्य कृत्यस्य विरुद्धम् अथ प्रवासिजनानां सत्यापनस्य वक्फ बोर्ड इत्येतस्य च उत्पाटनार्थम् आग्रहं कृतवन्तः आसन्। तावत् पुनरपि शिमलानगरस्य सञ्जौली क्षेत्रे एतत् प्रकरणम् अवलम्ब्य सेप्टेम्बर् मासस्य 28 दिनाङ्के बृहत् स्तरे प्रदर्शनस्य उद्घोषणा कृता अस्ति। अतः प्रशासनाय अपि शीघ्रं समाचरितुं समाह्वानं प्रकाशितमस्ति। केन्द्रप्रशासनं वक्फ बोर्ड इत्येतदाधृत्य संशोधनविधेयकं यथानयं समानयति। तावदेतदङ्गीकृत्य मुस्लिम समुदायस्य जनाः अपि प्रशासनस्य एतस्य पदक्षेपस्य समर्थनं कुर्वन्ति। एतस्यां शृङ्खलायाम् उत्तरप्रदेशप्रशासने वक्फ बोर्ड इत्येतस्य निदेशकः शफात हुसैन इत्येषः अनतिचिरमेव वक्फ बोर्ड इत्येतेन सम्बद्धस्य संशोधनविधेयकस्य विरोधं कुर्वतः जनान् लक्षितवान्। तेन उक्तं यत् ये संशोधनविधेयकस्य विरोधं कुर्वन्ति ते केवलं वक्फ बोर्ड इत्येतस्य साहाय्येन भूमिमेव अधिकृत्य तिष्ठन्ति इति स्पष्टतरम्। उत्तरप्रदेशस्य प्रयागराजे अग्रिमवर्षस्य जनवरी मासस्य 13 दिनाङ्कतः विश्वप्रसिद्धस्य कुम्भमेलकस्य आयोजनं भविष्यति। प्रायः मासद्वयं यावत् अनुष्ठास्यमाने आयोजने एतस्मिन् देशविदेशतः प्रभूतसङ्ख्यायां श्रद्धालुवृन्दानाम् आगमनस्य प्रबलानुमानमस्ति। एतस्मिन् सम्बन्धे अक्टोबर् मासस्य 25 तः 27 दिनाङ्कं यावत् प्रयागराजे इंडिया थिंक काउन्सिल् इत्येतत् कुम्भ कॉन्क्लेव इत्यस्य समायोजनं करिष्यति। एतस्मात् आयोजनात् पूर्वं 25 राज्येषु विशेषसमुपवेशनमपि अनुष्ठीयमानमस्ति। एतदन्तर्गतम् अचिरादेव बिहारराज्यस्य राजधान्यां पटनानगर्याम् 11 समुपवेशनं सम्बद्धं समायोजितं गतम्। एयर मार्शल अमरप्रीत सिंह इत्यसौ भारतीय वायुसेनायाः अग्रिमः प्रमुखः भवेत्। असौ वर्तमानस्य वायुसेना प्रमुखस्य वी.आर. चौधरी इत्येतस्य स्थानं गृह्णीयात्। ज्ञातव्यमस्ति यत् वर्तमानः वायुसेना प्रमुखः सेप्टेम्बर् मासस्य 30 दिनाङ्के सेवानिवृत्तः भवेत्। 84-19-शततमाब्दीके डिसेम्बर् मासे नियुक्तः युद्धविमानचालकः एयर मार्शल इति पदगतोपाधिभूषितः च अमरप्रीत सिंहः साम्प्रतं भारतीय वायुसेनायाः उपप्रमुखत्वं निर्वहन् अस्ति। स्वीये कार्यकाले एयर मार्शल अमरप्रीत सिंह इत्यसौ युद्धविमानदलस्य अग्रिमपङ्क्तिपरस्य वायुस्थानकस्य च नेतृत्वं वहितवान् अस्ति। ग्रामगताम् आधारभूमिमाश्रित्य विवाहस्य कथा समुपस्थापकं चलचित्रं लापता लेडीज इत्येतद्धि प्रतिष्ठिताय ऑस्कर पुरस्काराय विचारितं गतमस्ति। ऑस्कर इत्यस्य सर्वोत्तमवैदेशिकचलचित्रवर्गे एतत् चलचित्रं चितमस्ति इति अवधातव्यम्। चलचित्रस्य एतस्य महतीम् उपलब्धिम् अभिलक्ष्य भाजपा इत्येतस्य दलीयः सांसदः रविकिशन इत्यसौ प्रसन्नतां प्रकटितवान्। वस्तुतः रविकिशन इत्यसौ हि अत्र चलचित्रे भूमिकां विशिष्टां निर्व्यूढवान् अस्ति। पञ्चचत्वारिंशत्तम्यां चेस चैम्पियन्स् ओलम्पियाड् इत्यत्र प्रतियोगितायां भारतीयदलेन भव्यं प्रदर्शनं समाचरितम्। अथ प्रथमं तावत् मुक्तमहिलावर्गे स्वर्णपदकं विजितम्। अथ पुरुषवर्गे अपि तथैव स्वर्णपदकं विजितमासीत्। ऐतिहासिकं जयम् अवाप्य भारतं प्रत्यावर्तितस्य भारतीयदलस्य चेन्नईनगरे भव्यं स्वागतं समाचरितं जातम्। अत्रान्तरे शत्रुञ्जयक्रीडायां भारतीयपुरुषमहिलादलयोः स्पर्धित्वेन भ्रातृभगिन्योः आर् प्रगन्नानन्द वैशाली रमेशबाबू इत्येतयोः अपि चेन्नई विमानपत्तने भव्यं स्वागतं जातम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।